श्री नरेन्द्र मोदी अद्य प्रभाते एकादशवादने आकाशवाण्याः मन की बात कार्यक्रमे देश विदेशस्थ जनानां पुरतः निज विचारान् प्रस्तोष्यति। मासिक कार्यक्रमस्य इदं द्विसप्ततितमं संस्करणं भविष्यति। कृषक संघटनैः संभाषणार्थं प्रशासनाय प्रेषितं प्रस्तावपत्रं दिसंबर 29 संभाषणार्थं प्रस्तावः भाजपा दलेन आन्दोलनमिषेण राजनीतिकरणस्य आरोपाः कांग्रेस दले आरोपिताः। एनटीएफ इति दलेन ब्रिटेन देशे दृग्गोचरितस्य कोविड विषाणोः नूतन स्वरूपं निध्याय परीक्षणं आरब्धम्। उपचार निरीक्षणस्य रणनीतौ साक्षाधारित संशोधनेषु अपि चर्चा। कतिपय यूरोपीय देशेषु अद्य प्रारभते व्यापक स्तरे कोविड 19 सूच्यौषध वितरणं। जर्मनी, हंगरी, युगोस्लाविया देशैः महामारीं विरुध्य प्रारब्धं सूच्यौषध वितरणं। स्पेन, फ्रांस देशयोः अपि अद्यारभते सूच्यौषध वितरणम्। अपि च क्रीडावार्तासु इंग्लिश प्रीमियर लीग स्पर्धायां आर्सेनल इत्यमुना चेल्सी इत्यसौ एकं विरुध्य अंकत्रयेण पराभूतः। मैनचेस्टर सिटी इत्यनेन एवर्टन इत्यनेन एस्टन विला इत्यनेन च प्रतिद्वंदिनः पराभूय अप्रत्याशित रूपेण शीर्षस्थानम् अधिगतम्। अभिवादय, अहमस्मि शिक्षा, अत्र भवतां भवतीनां च स्वागतम् डीडी न्यूज वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य प्रभाते एकादशवादने आकाशवाण्याः मन की बात कार्यक्रमे देश विदेशस्थ जनानां पुरतः निज विचारान् प्रस्तोष्यति। मासिक कार्यक्रमस्य इदं द्विसप्ततितमं संस्करणं भविष्यति। कार्यक्रमोऽयं आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु आकाशवाण्याः वेबफलके www.newsonair.com इत्यत्र न्यूज ऑन एआईआर इत्याख्ये दूरभाषीय तन्त्रेऽपि उपपादयिष्यते। अस्य कार्यक्रमस्य प्रसारणम् आकाशवाण्याः दूरदर्शनस्य प्रधानमंत्री कार्यालयस्य सूचना प्रसारण मन्त्रालयस्य च यूट्यूब इति यूनालिका माध्यमेषु अपि साक्षात् प्रसारणं भविष्यति। आकाशवाणीतः हिन्दी प्रसारणात् परम् अस्य कार्यक्रमस्य क्षेत्रीय भाषासु अपि प्रसारणं भविष्यति। आन्दोलनरतैः कृषकैः प्रशासनेन साकं संभाषणस्य प्रस्तावः प्रदत्तः अस्ति। प्रशासनेन पूर्वमेव स्पष्टीकृतमस्ति यत् तत् प्रत्येकेषु अपि प्रकरणेषु संभाषणाय सज्जमस्ति। अत्रान्तरे भाजपा दलेन कांग्रेस दले कृषकाणां नाम्नि राजनीतिकरणस्य आरोपाः आरोपिताः। असम राज्यस्य यात्रायां गतः गृहमंत्री अमित शाहः अद्य मणिपुर राज्यस्य चूड़ा चंद्रपुरे मेडिकल कॉलेज इति चिकित्सा प्रशिक्षण महाविद्यालयस्य म्योंग खोंग मध्ये आईआईटी इति भारतीय प्रौद्योगिकीय संस्थानस्य इम्फाल मध्ये प्रशासनिक अतिथिगृहस्य राज्यस्य आरक्षी मुख्यालयस्य एकीकृत समादेश नियंत्रण केन्द्रस्य च आधारशिला स्थापयिष्यति। नामघर इत्येतेभ्यः वित्तीयानुदान वितरणम् अतिरिच्य अमित शाहः बाता द्रव्यथान इत्यस्मै सांस्कृतिक पर्यटन स्थलत्वेन विकासयितुमपि आधारशिला संस्थापयिष्यति। एनटीएफ इति राष्ट्रीय कार्यदलेन ब्रिटेन देशे दृग्गोचरितस्य कोविड विषाणोः नूतन स्वरूपं निध्याय परीक्षणम् आरब्धम्। उपचार निरीक्षणस्य रणनीतौ साक्ष्याधारित संशोधनेषु अपि चर्चा। प्रोक्तं च यत् विषाणोः परिवर्तित स्वरूपं दृष्ट्वा उपचारस्य वर्तमाना नियमेषु परिवर्तनस्य आवश्यकता नास्ति। केन्द्रीय माध्यमिक शिक्षा मण्डलस्य एकविंशत्युत्तर द्विसहस्रतम वर्षीय परीक्षाणां तिथयः अस्य मासस्य 31 घोषयिष्यन्ति। शिक्षामन्त्री रमेश पोखरियाल निशंकः एकस्मिन् ट्वीटर सन्देशे व्यलिखत् यत् सः दिसंबर 31 बोर्ड इति केन्द्रीय माध्यमिक शिक्षा मण्डलस्य परीक्षाणां तिथयः घोषयिष्यति। कोरोना महामारी कारणेन मध्य प्रदेशे नगरीय निकाय निर्वाचनानि मासत्रयार्थं विलम्बायितानि। निर्वाचनानि अस्मिन्नेव दिसंबर जनवरी मासद्वये विधेयानि आसन्। सम्प्रति आगामी वर्षस्य फरवरी 20 दिनांकात् अनन्तरं नगरीय निकाय निर्वाचन प्रक्रिया प्रारप्स्यते।
हंगरी देशे कोरोना संक्रमण विरुद्ध प्रवर्तिते युद्धे फाइजर बायोनेटेक समवाय द्वारा संयुक्त रूपेण विकसितस्य कोरोना सूच्यौषधस्य वितरणम् आरब्धमस्ति। कोरोना सूच्यौषधस्य वितरणम् स्वास्थ्य कर्मिभ्यः कृतम्। हंगरी देशे सूच्यौषधस्य वितरणमिदं यूरोप संघस्य अधिकांश देशानां तुलनायां पूर्वमेव आरब्धम्। हंगरी देशे कोरोना संक्रमणस्य 15,000+ प्रकरणानि सन्ति। तत्रैव अनया महामार्या 8,000+ जनाः मृत्युमुपगताः सन्ति। यूरोपीय संघस्य कतिपय देशेषु अद्य प्रभृति कोरोना संक्रमणस्य सूच्यौषध वितरणम् आरप्स्यते। यूरोपीय महाद्वीपस्य सर्वेषु देशेषु बायो एनटेक इत्यनेन फाइजर इत्यनेन च विकसितम् आद्यं कोरोना सूच्यौषधम् तत्र सम्प्राप्तमस्ति। सूच्यौषधस्य प्रारभतः पूर्वं यूरोपीय देशेषु आशा ज्योतिः ददीप्यते। अधिकतर देशेषु सूच्यौषधस्य प्रथम वितरण चक्रे 10,000 मितानि एव उपपादयिष्यन्ते। तत्रैव सूच्यौषधस्य वितरणस्य बृहदाभियानं जनवरीतः प्रारप्स्यते इति आशास्यते। इंग्लिश प्रीमियर लीग स्पर्धायां आर्सेनल इत्यमुना चेल्सी इत्यसौ एकं विरुद्ध्य अंकत्रयेण पराभूतः। मैनचेस्टर सिटी इत्यनेन एवर्टन इत्यनेन एस्टोन विला इत्यनेन च प्रतिद्वंदिनं पराभूय अप्रत्याशित रूपेण शीर्षस्थानं अधिगतम्। मेलबर्न क्रीडांगणे ऑस्ट्रेलियायाः साकं द्वितीय दिवसस्य क्रिकेट निकष स्पर्धायाः प्रथमदिनस्य क्रीडा समाप्तिं यावत् भारतेन स्वीय प्रथमे पर्याये एक क्रीडकस्य हानौ 36 धावनांकाः समर्जिताः। चेतेश्वर पुजारा 7 धावनांकैः, शुभमन गिलश्च 28 धावनांकैः सह क्रीडायां यथावस्थमेव स्थिरौ वर्तेते। चतस्रीणां स्पर्धानां श्रृंखलायां ऑस्ट्रेलिया दलं 0-1 एकांकेन अग्रे वर्तते। प्रिय दर्शकाः, विश्व ज्ञान विज्ञान संवलितः एतत् क्रमिकः वार्तावली इति वैश्विक संस्कृत कार्यक्रमो अद्य पुनः प्रसारयिष्यते। स्वीयाः प्रतिक्रियाः प्रेषयन्तु अस्माकं सामाजिक संचार संकेताः अवधारणीयाः इति जीमेल ddnews4sanskrit@gmail.com, फेसबुक ddnews संस्कृत, ट्विटर @ddnews संस्कृत, यूट्यूब https। वार्ता संस्करणम् एतत्। ईशावास्यमिदं यत्किञ्चित् यां जगत् तेन जगतेन भुञ्जीथा मागितः कस्यचित् धनम्। मम यत् किमपि वस्तु तत् सर्वं परमेश्वरस्य अकालपुरुषस्य चास्ति। भाई इनू अंदर ले जाओ, ऑटोमेटिक पड़े वाली मशीन ना उत्ते चढ़ाओ, स्वाद आ जाएगा इनू जरा। एक ओंकार सपना आना है तो आ रहा, हमें कुछ फेर नहीं है, भगवान के घर देर है अंधेर नहीं है। वार्ता संस्करणम् एतत् सम्पद्यते। धुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।